लक्ष्मी मे चाग्रत पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपरायणा देवी श्रीकृष्णमनमोहिनी जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठे भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात् कवचस्यास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषु लोकेषु कीर्तितम् भूजपत्रे समालिख्य रोचनाकुङ्कुमेन तु धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्रं धनाप्ती लभते धनं मोक्षाप्ती मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणी लभते पुत्रं वन्द्या च गर्भिणी भवेत् धारयेद्यदि कण्ठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या स एव विष्णुवद्भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले पठेद्वा पाठयेद्वापि शृणुयात् श्रावयेदपि सर्वपापविमुक्तस्तु लभते परमां गतिम् सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद्धारणादस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा वन्द्या विपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनं शृणुयाद्याः शुद्धबुद्ध्या द्वौ मासौ विप्रवक्त्रतः सर्वान् कामानवाप्नोति सर्वबन्धाद् विमुच्यते मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि रोगी रोगाद् विमुच्येत पठनान्मासमत्यतः लिखित्वा भूजपत्रे च अथवा ताडपत्रके स्थापये नियतं गेहे नाग्निचौरभयं
शृणुयातारयेद्वापि पठेद्वा पाठयेदपि यपुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवताः बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्याशक्ति सदा लक्ष्मी भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसे ध्रुवम् इति श्री लक्ष्मी कवचम्।